हरि ओं नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य दशमं दिनम्. If any of you have already done that exercise of studying about the names given in the shloka, names of Shuras or the Shankas, you can take few minutes to describe them. Yeah. नमस्कारः मित्राणि, सर्वेभ्यः। यदा महोदय अत्र आहूतवान् एतस्मिन् भगवद्गीतायां प्रथम अध्याये ये अत्र भिन्न भिन्न योद्धारः सन्ति, कौरवपक्षे वा पाण्डवपक्षे वा, एतस्मिन् अहं पुरजित्, कुन्तिभोजः, काशीराजा त्रयः योद्धार इदानीं स्वीकृत्य अहम् वदामि। प्रथमं पुरजित्। कुन्तिभोजस्य पुत्रः पुरजित् इति महाभारतग्रन्थे उल्लेखितम्। एषः पाण्डवानां माता कुन्त्याः भ्राता आसीत्, अतः पञ्चपाण्डवानां मातुलः एषः पुरजित्। महाभारतयुद्धे पाण्डवपक्षे युद्धं कृतवान्। स्वस्य पुत्रैः सह अनेक कौरवयोद्धारान् परास्त कृतवान्। युद्धौ चतुर्दश दिने द्रोणाचार्यस्य हस्तौ वीरगतिं प्राप्तवान्। अस्य द्वौ भ्रातारौ दृष्टकेतुः बृहदक्षत्र अपि तथैव आचार्यस्य हस्तौ एव वीरगतिं प्राप्तवन्तौ। कुन्तिभोजः। भोज यद्वंशजः इत्युक्ते सः भोजवंशजः, यदुवंशजः। एतद् द्वये कथम् इति अहं न जानामि, परन्तु तथैव अत्र दत्तमस्ति। अवन्तेः उत्तरभागे अस्य साम्राज्यम् आसीत्। सन्तान अभावेन यादववंशजः अन्य राज्ञः शूरसेनस्य पुत्री कुन्तीं दत्तस्वीकारं कृत्वा तस्याः पोष्यपता अभवत्। इत्युक्ते एडाप्टेड् अथवा सः दत्तपुत्री, इस् द फादर्। कुन्तेः अपरनाम पार्थी। एषा वासुदेवस्य अनुजा आसीत्। वयम् अर्जुनं पार्थ इति जानीमः खलु, तद्धितप्रयोगम् अस्ति अत्र। पृथायाः अपत्यं पुमान्, अतः पार्थ इति। एषा पार्थी, कुन्ती पार्थी पूर्वम्। अतः कृष्णस्य एषा कुन्ती मातुलानी च। काशीराजा। इदानीं काशेः राजा, तस्य पुत्रसन्तानं नास्ति। तिस्रः पुत्र्यः सन्ति। चित्राङ्गदः सत्यवतेः पुत्रः, वीरः, स्वेच्छाचारी च। इत्युक्ते कौरवेषु शन्तनोः पत्नी आसीत् सत्यवती। तस्य पुत्रः चित्राङ्गदः वीरः, परन्तु स्वेच्छाचारी च। गन्धर्व प्रति युद्धं कृत्वा मरणं प्राप्तवान्। तस्य अनुजः विचित्रवीर्यः, लघुबालकः सः। अतः राज्यभारं भीष्म एव वहितवान्। यदा विचित्रवीर्यः विवाहयोग्यः अभवत्, तस्य विवाहं कर्तुं भीष्मः चिन्तयन् आसीत्। सः किं कृतवान्? एकस्मिन् दिने काशीराजा स्वस्य पुत्रः कृते किं कृतवान्? स्वयंवरं प्रकटितवान्। तत्र काश्यां काशीराजः तिस्रः पुत्र्यः विवाहयोग्याः, अतः सः राजा स्वयंवरं घोषितवान्। देशविदेशानां भिन्न भिन्न राज्यानां योग्य युवराजानः काश्यां काशीराज्ञः सम्मुखे आगतवन्तः। स्वयंवरं राजानः मध्ये एका स्पर्धा भवति। अत्र स्पर्धायाः वस्तु तिस्रः काशीराज्ञः पुत्रयः। ताः जेतुं योग्य विषयः प्रत्येक युवराजस्य सुन्दरता, प्रतिभा, शक्ति, सामर्थ्यम्, एते सर्वे गुणाः भवन्ति।
अतः कन्याः यं यं राज्ञानम् इच्छन्ति तं तं तस्य तस्याः पति स्थानं दातुमर्हन्ति। अतः एव एतद् स्वयंवरः यस्मिन् युवती स्वस्य इच्छानुसारे योग्य युवराजं चित्वा तस्य ग्रीवे पुष्पहारं स्थापयित्वा स्वस्य मनोभिप्रायं सर्वेषां सम्मुखे प्रकटयति। अत्र आश्चर्यकरदृश्यमस्ति भीष्मस्य उपस्थितिम्। एषः वीर्यवान् आजन्म ब्रह्मचारी, परन्तु अत्र किमर्थमागतम् इति सर्वेषु मध्ये राजसभायाम् आश्चर्यचर्चा विषयम् आसीत्। एषः जीवनपर्यन्तं विवाहं न करोमीति तस्य पितरं प्रतिज्ञां कृतवान्। अत्र किमर्थम् आगतवान्? प्रायः स्पर्धां द्रष्टुमागतवान् अथवा कोऽपि इच्छा एतस्मिन्नपि जातः वा? एवं सभायां तस्य अपहास्यं कृतवन्तः। एते सर्वे मध्ये चर्चां कृत्वा तस्य अपहासं, कस्य? भीष्मस्य अपहास्यं कृतवन्तः सर्वे। स्वयंवरे उपस्थिताः तिस्रः कन्याः अपि भीष्मं त्यक्त्वा अग्रे गतवन्तः। पुनः यदा सर्वे हस्तवन्तः सन्तः भीष्मः अत्यन्तं कुपितः अभवत्। ते सर्वे न जानन्ति तस्य अनुजं कृते आगतवान् इति। कुपितः भीष्मः तत्र उपस्थित सर्वान् योद्धारान् काशीराजस्य सुनयनान् अपि पराजयित्वा बलात्कारेण तिस्रः कन्याः रथे स्थापयित्वा स्वस्य राज्यं प्रति प्रस्थानं कृतवान्। कन्यानां नामानि अम्बा, अम्बिका, अम्बालिका च। अत्र विशेषम् अम्बा स्वोपदेशराजानं शाल्वं प्रति मनसि अनुरक्ता आसीत्। सः भीष्मेन सह मार्गे एव कन्यान् संरक्षितुं युद्धं कृत्वा पराजितः अभवत्। भीष्मः यदा तं शाल्वं मारयन् आसीत् तिस्रः कन्याः तं जीवनदानं दातुं प्रार्थितवन्तः। तमत्रैव त्यक्त्वा राजधानीं प्रति गतवान्। यदा विवाहमण्डपं प्रति आनीयः सन्तः मार्गे सर्वेषु कन्येषु अग्रजा अम्बा तस्याः मनोभावान् भीष्मम् उक्तवती। तं विषयं परीक्षित्वा भीष्मः यथा आवश्यकम् अम्बां स्वोपदेशां राजानं कृते प्रेषितवान्। अम्बा शाल्वं सर्वम् उक्त्वा तस्यां स्वीकर्तुं प्रार्थितवती। सः तिरस्कृतवान्। अहं भीष्मेन पराजितः, अतः योग्यः न, भीष्म एव अर्हः इति। अत्र किञ्चित् विषयः अग्रे बृहत् कथा अस्ति। सा कथं अनन्तरं तस्य पुरुषः पुरुषरूपेण आगच्छति, शिखण्डी भवति, तत् अनन्तरं वयं जानीमः। इदानीं शङ्काः। पाञ्चजन्यं पञ्चभूतानां सम्मिल्य निर्मितम् इत्यतः एतन्नामेन प्रोक्तम्। एतत् श्रीकृष्णस्य शङ्खम् अस्मिन् महाभारतयुद्धे तदेव सः प्रयोजितवान्। एतद् विष्णोः अपि शङ्खम् अपि अत्र वेदे वा महाभारते वा अपि अस्ति, पुराणेषु अस्ति। श्रीकृष्णस्य इदानीम् अधीने अस्ति। एते पञ्चभूतानि अस्मिन् शङ्खां पञ्चभूतानि सन्ति। इत्युक्ते एतद् शङ्खं पञ्चभूतानाम् उपयुज्य पञ्चभूतपदार्थानि उपयुज्य एव निर्मितम्। सृष्ट्यादे शब्दं यदा सनातन प्रप्रथम सृष्टि आदौ यद् अस्ति शब्दं, तदपि एतद् शङ्खम् अस्माकं श्रावयति इति अपि अत्र उक्तमस्ति।
एतद् दुग्धं वा चन्द्रः इव श्वेतवर्णे भवति। तस्य परितः स्वर्णजालः, तस्मिन् रत्नानि अपि अन्तर्भूताः भवन्ति। देवदत्तं कोऽपि दिव्यपुरुषेण दत्तं पुरस्कारम् इति देवदत्तं, परन्तु इदानीं देवदत्तम् इति अर्जुनस्य शङ्खं। तथैव पौण्ड्रं, मणिपुष्पकः, सुघोषः, परन्तु इदानीम् अद्य शङ्खद्वयमेव अहं लिखितवान्। अस्तु महोदय, धन्यवादः। धन्यवादः मित्राणि। धन्यवादः महोदय। सो प्रायशः एतादृशम् अन्ये अपि प्रयत्नं कुर्वन्तु इति मम प्रार्थना। Thank you all for watching this video online. If you have anything to ask or share, you can post them on the comment section below. If you like to join this live course, you can use the link given in the description for registration, and make sure that you meet the prerequisites of the course. And if you like this course, please like and share this course with others. And धन्यवादः। वयं पुनः मिलिष्यामः।